श्रीमत्यै गोदायै नमः श्रीमते रामानुजाय नमः श्रीमते निगमान्त महादेशिकाय नमः श्रीमते श्रीरंगरामानुज महादेशिकाय नमः श्रीमते श्रीवराह महादेशिकाय नमः अस्मद्गुरुपरम्परायै नमः नीलातुङ्गस्तनगिरितटी सुप्तमुद्बोध्य कृष्णम् पारार्थ्यं स्वं श्रुतिशतशिरःसिद्धमध्यापयन्ती स्वोचिष्टायां स्रजिनिगलितं याबलात्कृत्य भुङ्क्ते गोदा तस्यै नम इदमिदं भूय एवास्तु भूयः। नमस्सभायै। संस्कृते क्रियमाणे त्रिपाय उपन्यासे अद्यतनपद्यं भवति षोडशम्। आद्य पंचकेन तत्वहित पुरुषार्थाः विशदीकृताः एवं भगवतः पंच स्थितयः अपि सूचिताः परव्यूह विभव अर्चा अंतर्यामीति अथवा अंतर्यामी अर्चेति। तदनन्तरं दशपद्यैः पेटिकाद्वये भावितैः षष्टपद्यमारभ्य दशमपद्यपर्यन्तम् एका पेटिका, एकादशपद्यमारभ्य पञ्चदशपद्यपर्यन्तम् अन्या पेटिका। तैः बहवः गोपकन्याः उद्बोधिताः उत्थापिताः। तयोः भेदः आसीत्, अत एव आद्यपञ्चकेन अर्थतः द्वितीयपञ्चकेन पञ्च गोपकन्याः उत्थापिताः, तृतीयपञ्चकेन अन्याः पञ्चगोपिकाः उत्थापिताः। अनेन सर्वाः अपि गोपकन्याः उत्थापिताः इति भावः, सर्वाः अपि उद्बोधिताः इति भावः। इदानीं ताश्च सर्वापि मिलित्वा नन्दगोपस्य घृतं प्राप्तवत्यः। इदं च पद्यमारभ्य क्रमेण द्वारपालकानाम्, अनन्तरं नन्दगोपस्य, यशोदायाः, बलरामस्य, नपिन्नै, नीलादेव्याः, अनन्तरं कृष्णस्य इति क्रमेण तेषाम् उद्बोधनं भवति। तदनन्तरं प्रार्थना, स्तुति, तस्यापि तदनन्तरं प्रबन्धस्य फलप्रापणं समापनम् इति वर्तते। अद्यतनपद्यं भवति नायगनाय निन्द्रनन्दगोपनुडय कोयिल् कापाने குடித்தோன்றும் தோரண வாசல் காப்பானே மணிக்கதவம் தாழ் திறவாய் ஆயர் சிறுமியரோ முக்கு அரை பறை மாயன் மணிவண்ணன் நென்னலே வாய் நேர்ந்தான் தூயோமாய் வந்தோம் துயிலகப்பாடுவான் வாயால் முன்ன முன்னம் மாற்றாதே அம்மா நீ நேயநிலை கதவம் நீக்கேலோ ரெம்பாவாய் நாயகனாய் நின்ற நந்தகோபனுடைய கோயில் காப்பானே கொடித்தோன்றும் தோரண வாசல் காப்பானே மணிக்கதவம் தாழ் திறவாய் ஆயர் சிறுமியரோமுக்கு அரைபறை மாயன் மணிவண்ணன் நென்னலே வாய் நேர்ந்தான் தூயோமாய் வந்தோம் துயிலையப் பாடுவான் வாயால் முன்னமுன்னம் மாற்றாதே அம்மா நீ நேர்நிலை கதவம் நீக்கேலோ ரெம்பாவாய். नन्दगोपः नन्दगोपः धनाढ्यः खलु, कृष्णः एव तस्य पुत्रः। गवां समृद्धिः आसीत्, अत एव तस्य गृहमपि बृहदासीत्। तर्हि तत्र पालकाः आसन्, द्वारपालकाः,
ध्वजपालकाः इति तत्र तत्र गृहपालकाः आसन्। यदि किमपि गृहं प्रति गच्छामश्चेत् तत्र पालकाः सन्ति चेत् प्रथमं तैरेव सम्पर्कः जायते, किमर्थं वयम् आगतवन्तः, केन सह सम्पर्कः करणीयः इत्यादिकं सर्वे तत्र निवेदनीयं भवति खलु। तदनन्तरं ते खलु अन्तः गत्वा अनुमतिं प्राप्य अस्माकं प्रवेशयन्ति। एष एव लोकेपि एषा एव रीतिः खलु। किन्तु अत्र किं सूच्यते अनेन पद्येन गोदादेव्या, भागवतान् श्रीवैष्णवान् तेषां येपि भागवताः स्युः तैः द्वारा एव भगवान् प्रापणीयः। तत्र स्वयमेव गत्वा स्वस्य परिचयः न दातव्यः। भागवतैः द्वारा, आचार्यैः द्वारा एव भगवान् गन्तव्यः तेषाम् अनुमतिं प्राप्य इति हि पुराणरीतिः, पुराणपन्थाः। भागवतानाम् अनुमतिं प्राप्य एव भगवान् प्राप्तव्यः इति तत्सूचितमेव अस्य पद्यस्य अर्थः। भगवन्तं द्रष्टुं वन्दनं कर्तुं यदा वयं मन्दिरं प्रति गच्छामः तदा विश्वक्सेन जयत्सेन कालः सिंहमुख इत्यादीन् क्षेत्रपालान् नमस्कृत्य तदनन्तरं कुमुदं कुमुदाक्षं सुमुखं सुप्रतिष्ठितम् इत्यादीन् नगरपरिपालकान् तानपि नमस्कृत्य तदनन्तरं चण्डं प्रचण्डं जयं विजयं भद्रं सुभद्रम् इत्यादीन् द्वारपालकानपि तानपि नमस्कृत्य एव तदनन्तरं भगवतः वन्दनम् इति। नायकनाय निन्द्र नायकन् नायकः, अस्माकं नायको भूत्वा यः तिष्ठति अत्र नन्दगोपः, स एव अस्माकं स्वामी। नन्दगोपनुडय सः कः, तस्य नाम किं? नन्दगोपः। नन्दगोपः तस्य कोयिल् कापाने। सामान्यतः कोयिल् इत्युच्यते चेत् मन्दिरं सूचितं भवति, किन्तु अत्र गृहमेव स्यात्। नन्दगोपस्य गृहमेव कोयिल् मन्दिरम्, अथवा कृष्णः साक्षात् भगवान् कृष्णः तत्र वर्तते खलु। यत्र कृष्णः वर्तते तदेव मन्दिरं कोयिल् इति। नन्दगोपनुडय कोयिल् कापाने, नन्दगोपस्य गृहपालक, नन्दगोपस्य गृहपालक प्रधान आरक्षक प्रधानपालक इति तस्य स्तुतिं कुर्वन्ति। यजमानस्य स्तुतिं कृत्वा तदनन्तरं तस्य सेवकस्य स्तुतिं क्रियते चेत् तस्यापि सन्तोषः जायते। यदि कोऽपि महतः कस्यापि सेवकः शेषः भवति तर्हि तस्य परिचयप्रधानवेलायां एतं जानाति वा, एतम् एषः तस्यैव सेवकः, प्रधानमन्त्रिणः सेवकः, राष्ट्रपत्युः सेवकः इति उच्यते चेत् तस्य सेवकस्य महान् सन्तोषः जायते, गर्वः जायते। तद्वत् नायकनायनेन्द्र नन्दगोपनुडय कोयिल् कापाने। अस्तु, सः इदानीम् अनुमतिं दत्तवान्, अन्तः प्रविशन्ति। तदनन्तरं तस्य ध्वजस्तम्भस्य पालकः कोऽपि वर्तते। कोडित्तोण्डुं तोरणवासल् कापाने, कोडि ध्वजं ध्वजस्तम्भस्य
पालक तस्य नन्दकोपस्य गृहं तु विशालं बृहत् अतएव तस्य अन्वेषणं कर्तुं क्लेशः मा भवेत् यस्य कस्यापि तथापि तस्य माहात्म्यं सूचयितुं ध्वजस्तम्भः वर्तते नन्दकोपस्य गृहमिति ध्वजस्तम्भः कोऽपि तत्र वर्तते तस्यापि एकः पालकः अस्ति सः इदानीं एताः बालिकाः निवारयति किं जातं के यूयं कुत्र आगवत्यः आगतवत्यः इति मणिकदवं ताळ्तिरवाय् सुवर्णैः रत्नैः सम्यक् भूषितम् एतद्द्वारम् उद्घाटय उद्घाटयतु भवान् मणिकदवं ताळ्तिरवाय् किमर्थं द्वारस्य उद्घाटनं कः युष्माकं कृते अनुमतिं दत्तवान् तर्हि ताः वदन्ति आयर् सिरिमियोरोमुक् अरै परै मायन् मणिवन्नन् नेन्नले वायनिर्न्दान् वयं खलु बालिकाः गोपकन्याः मुग्धाः अस्माकं कृते व्रतपूरणार्थं किमपि वाद्यविशेषं भवति तदेव परे इति तत् अवश्यं दास्यामि मम गृहम् आगच्छन्तु श्वः प्रातः एव मम गृहम् आगच्छन्तु अवश्यं ददामि अवश्यं दास्यामि इति हि मायन् मणिवन्नन् नेन्नले वायनिर्न्दान् सः कः मायन् मायन् इति स्तुतं भवति पुनः भगवान् आचर्य चेष्टावान् मणिवन्नन् नीलरत्नानां वर्णसदृशः मणिवन्नन् एषः विशेषविचारः भगवतः रूपं भवति वा रूपस्य वर्णः कः इति नीलमेघश्यामलः इति सः स्तूयते किन्तु यदा सः श्रिया एवं गोदया सः वर्तते तर्हि तस्य वर्णः विपरिणमते परिवर्तनं याति इति स्तुवन्ति वेदान्तदेशिकाः वेदान्ताचार्याः तेषां गोदास्तुत्या एवमेव अनुभवः यदा आचार्याः भगवन्तं मङ्गलाशासनं कर्तुं यान्ति वयं तु भगवतः दर्शनं प्राप्तुं तस्य वन्दनं कर्तुं वयं गच्छामः आचार्याः महाकवयः ते यदा गच्छन्ति ते मङ्गलाशासनं कर्तुं गच्छन्ति कुर्वन्ति देवनायकस्यापि एवमेव तस्य वर्णस्य वर्णनं कुर्वन्ति वेदान्तदेशिकाः अत्र तु मणिवन्नन् इत्युक्ते नीलरत्नानां वर्णसदृशः नेन्नले वाणिर्दान् ह्यः एव अस्माकं कृते उक्तवान् अवश्यम् आगच्छन्तु इति अनृतं नोक्तपूर्वं मे न च वक्षे कदाचन एतत्ते प्रतिजानामि सध्येनैव शभामि ते इति हि सभाम् इति हि रामस्य वचनं भवति प्रतिजानामि प्रतिज्ञातवान् प्रतिज्ञां कृतवान् कृष्णः कृष्णः कः रामः सः पूर्वमेव रामावतारे उक्तवान् अनृतं नोक्तपूर्वं मे न च वक्ष्ये कदाचन एकवारम् उक्तवान् चेत् तत् अवश्यं तस्य वाचः तत् सा च वाक् पूर्णा भवेत् इति मम सङ्कल्पः इति भगवान् स च भगवान् अस्माकं कृते एवम् उक्तवान् ह्यः तुयिलयपाडुवान् तुयोमाय् वन्दो तस्य सुप्रभातं गातुं वयमिदानीं स्नानादिकं कृत्वा पूताः
सत्यः अत्र आगताः। तस्य प्रबोधनं कर्तव्यं, प्रथमं स्तुत्यादिकं करिष्यामः, तदर्थं द्वारस्य उद्घाटनं कुरु करोतु इति भावः। तर्हि स च ध्वजपालकः, द्वारपालकः सर्वे तत्र आगताः, तेपि जानन्ति एताः बालिकाः कृष्णप्रियाः, तेषामपि कृष्णः प्रियः, कृष्णः कृष्णस्यापि एताः प्रियाः इति। ये च गृहपालकाः सन्ति तेषामपि अधिकारः वर्तते खलु, ते स्वयं कदापि स्वयमेव निर्णयन्ति तत्र आगतः नरस्य अनुमतिं दास्यामो वा न वा इति। ते किमपि वदन्ति। इदानीं यजमानः नायकः स्वामी कार्यग्रस्तः अस्ति, नो चेत् शेते इदानीं केपि मुख्य अतिथयः आगताः, अतः यूयं न अर्हत, त्वं न अर्हसि तं तैः सह इदानीं सम्पर्कं कर्तुम् इति किमपि उक्त्वा निवारयन्ति खलु। तद्वत् ये च पालकः तत्र सन्ति, किन्तु ते जानन्ति एताः बालिकाः कृष्णप्रियाः इति, किमपि तेषां वाचं श्रोतुं, चमत्कारवाचं श्रोतुं किमपि वदन्ति, कृष्णः अत्र नास्ति, नन्दगोपः बहु कुपितः वर्तते, एवं किमपि वदन्ति। तर्हि शरणं यान्ति ताश्च बालिकाः, वायाल् मुन्नमुन्नं मात्रादे अम्मा, यत्किमपि मा वदन्तु, यत्किमपि मा वदन्तु, समयः जातः, अम्मा अम्मा इति स्त्रियः एव आह्वयन्ते, किन्तु यत्र मर्यादा यत्र अधिकतया वर्तते, प्रेमा यत्र अधिकतया वर्तते, पुरुषाः अपि अम्मा इति पदेन आह्वयन्ते। नेयनलेकदवं नीक्, भवान् इदानीं द्वारस्य उद्घाटनं करोतु इति प्रार्थनां कुर्वन्ति अन्तः। एष एव अर्थः नायकना निण्ड नन्दगोपनुडय कोयिल् कापाने इति इत्यस्य पद्यस्य। अत्र स्वापदेशे आद्यपञ्चकात् अनन्तरं विद्यमानेन पञ्चकद्वयेन दश इन्द्रियाणि प्रबोधितानि, कर्मेन्द्रियाणि पञ्च, ज्ञानेन्द्रियाणि पञ्च। इन्द्रियैः सह मनसा सह वर्तमानाः वयं सर्वेपि मोहिताः। तर्हि एकैकस्यापि इन्द्रस्य निग्रहः कर्तव्यः, तर्हि एकैकस्यापि इन्द्रियस्य प्रबोधनं भवेत् इति स्वापदेशे उच्यते। षोडशपद्येन अनेन मनसः प्रबोधनं क्रियते इति भाव्यते। अम्मा इति आचार्यान् सम्बोध्य तेषां सम्बोधनं कृत्वा ते किं कुर्वन्ति, मन्त्राः एव द्वाराणि, द्वारस्य उद्घाटनं मन्त्रोपदेशं, मन्त्रोपदेशः इति। तेभ्यः मन्त्रोपदेशं प्राप्य
तस्य मननादिकं कृत्वा तदनन्तरं भगवन्तं द्रक्ष्यामः। भगवानेव नायकः, तस्य नायकस्य रक्षकाः आरक्षकाः आचार्याः इति भावः। अत्र एकं किञ्चित् ऐतिह्यं वर्तते। नञ्जीयर् इति आचार्याः आसन्, नम्पिळ्ळै इत्यपि आचार्याः आसन्। नञ्जीयर् सदाचार्याः नम्पिळ्ळै सदाचार्यं प्रति एवम् उक्तवन्तः, रसवादं कैपट्टवन् इरिन्द विडमेल्लां पोन्नामा पोले प्रमेयं कैपट्टवनुक्कु चोल्लिट्रेल्लां वार्तयाम् इति। लोके रसायनं किञ्चित् वर्तते, येन लोहः अपि सुवर्णं भवति। बहुप्रायासेन कोऽपि तच्च रसायनं प्राप्तवान्, तस्य निर्माणं कृतवान्। अन्यः कोऽपि आयाति, सोऽपि तेन रसायनेन लोहं सुवर्णं कर्तुं शक्नोति खलु। तद्वत् येषाम् उपदेशः जातः, प्रमेयस्य उपदेशः, प्रमेयज्ञानं येषां भवति, भगवन्तं ये जानन्ति, भगवद्भक्तिं भागवतभक्तिं तेषां कैङ्कर्यं ये कुर्वन्ति, ते यत्किमपि कुर्वन्ति तदेव शास्त्रं भवति इति भावः। सामान्यतः शास्त्रम् इति किञ्चित् वर्तते, तस्य पालनं कर्तव्यं, शास्त्रस्य आज्ञा वर्तते खलु, तस्य पालनं कर्तव्यं, तदेव आचारः भवेत्। किन्तु भगवद्भागवतानां प्रीतिं ये सम्पादितवन्तः, भगवद्भागवतानां भक्तिं ये कुर्वन्ति, ते यत्किमपि कुर्युः तदेव शास्त्रं भवति इति हि तत्र स्वारस्यं। तदेव शक्ति तेषां, यतोहि भगवन्तं ज्ञातवन्तः खलु। अत एव इत्युक्त्वा विरमामि। श्रीमत्यै गोदायै नमः, श्रीमते रामानुजाय नमः, श्रीमते निगमान्तमहादेशिकाय नमः। अग्रिमध्वनि मुद्रणे सप्तदशपद्यस्य अर्थम् अनुभविष्यामः। धन्यवादः।